दत्तं कदा भवितुम् अर्हति? आम् विकल्पेन भवति, यतोहि विभाषा इति पदम् अस्ति। अस्तु, तर्हि गोशब्दस्य प्रकृतिभावः भवति, किन्तु कदा भवति? अत् परे भवति, यदा ह्रस्वकारः परे भवति तदा। पुनश्च किं भवेत्? पदान्तः भवेत्, पदान्तः भवेत्, यदा गोशब्दः पदान्ते पदान्तः अस्ति इत्युक्ते पदान्त पदान्त एङन्तश्च गोशब्दः भवतु, इत्युक्ते तादृशः गोशब्दः भवतु यस्य पदस्य अन्ते एङ् प्रत्याहारस्थवर्णः अस्ति। इत्युक्ते गोशब्दस्य तु एङ् इति एकारान्तं रूपं न मिलत्येव, अतः ओकारान्तम् एव रूपं मिलिष्यति। अतः गोशब्दः तु भवतु किन्तु तस्य पदान्ते एङ् भवतु, एङन्त गोशब्दः भवतु किन्तु पदान्त एङन्तः भवतु, पदस्य अन्ते एङ् प्रत्याहारस्थवर्णः परे भवतु, तादृशस्य गोशब्दस्य अतिपरे प्रकृतिभावः भवति। इत्युक्ते सन्धिकार्यं न भवति किन्तु तत् कार्यं विकल्पेन भवति इति अस्माभिः सर्वत्र विभाषा गो इत्यस्य अर्थः दृष्टः आसीत्। पुनः अस्य आम् वदन्तु, वदन्तु आम् रूपाणि स्वीकर्तुं शक्नुमः किन्तु एङन्त एव भवतु। आम् अस्ति खलु, तर्हि एङन्त स्वीकर्तुं शक्नुमः, एङन्त भवतु गोशब्दः, पदान्ते तस्य एङ् विद्यमानं भवतु केवलम्। पुनश्च अत्परे भवति चेत् प्रकृतिभावः कर्तुं शक्यते। एवं सामान्येन संशयः समुदेति खलु, गो इति अस्ति चेत् ओकारान्तः अस्ति, एङन्तः नास्ति, तदर्थम् ओ इत्यस्य सम्बन्धः अत्र द्रष्टव्यः। पुनः यत्र एङन्तः मिलति, एकारान्तः मिलति, तत्र एकारान्तः स्वीकरणीयः। अस्तु, तर्हि पदान्त एङन्त गोशब्दः भवतु, ततः परे ह्रस्वकारः भवति चेत् प्रकृतिभावः। अस्य उदाहरणम् अस्माभिः दृष्टम् आसीत्, किम् आसीत् उदाहरणं वदन्तु? गो अग्रम् आसीत् खलु, अतः गो अग्रम्। अत्र पदान्त एङन्त गोशब्दः अस्ति, पुनः अत् परे अपि अस्ति, अतः प्रकृतिभावः जातः। पुनः अद्य अस्य प्रत्युदाहरणं वयं द्रक्ष्यामः। अस्तु, गोः अग्रम् इति तत्र समासः वर्तते। अस्तु, अतः पदान्तः भवति इत्युक्ते समासे एवं तु विभक्तेः लुक् भवति सुपोधातु प्रातिपदिकयोः इत्यनेन, विभक्तेः लुक् भवति, किन्तु तथापि प्रत्ययलोपे प्रत्ययलक्षणम् इति कृत्वा तत् प्रत्ययान्तम् एव भवति, अतः पदान्तगोशब्दः पदान्तः भवति सः। पुनः अद्य एतस्य प्रत्युदाहरणम् अस्माभिः द्रष्टव्यम्। अस्तु महोदय, आम् वदन्तु। इत्येव नियमः अस्ति सर्वत्र विभाषा गो इति सूत्रे गोशब्दस्यैव नियमः वर्तते, अन्यः कश्चनापि एङन्तशब्दः स्वीकर्तुं न शक्यः अस्य सूत्रानुसारं। गोशब्दः एव एङन्त अस्माभिः अपेक्षितः। अस्तु, अद्य एतस्य प्रत्युदाहरणं पश्यामः। इत्युक्ते एङन्त उक्तम् अस्ति, पदान्त एङन्त गोशब्दः यदुक्तं तत् किमर्थम् उक्तम्, तत्र यदि एकैकम् अपसारयामः चेत् किं भवति, अतः अथवा तस्य किं प्रयोजनम् अस्ति इति उदाहरणमाध्यमेन यदा विस्पष्टयति तदा तदेव उदाहरणं प्रत्युदाहरणम् इत्युच्यते। अस्तु, तर्हि पूर्वम् उक्तमस्ति एङन्तस्य किम् इत्युक्ते एङन्त इति विशेषणं दत्तम्, एङन्तस्य गोशब्दस्य इत्यपि विशेषणम् अस्ति, पुनः पदान्तोपि भवेत् एङन्तोपि भवेत्, अतः पदान्त एङन्त इति कथनस्य किं प्रयोजनम् अस्ति इति वदति। अत्र उदाहरणं दत्तं चित्रग्वग्रम्। अस्तु, किम् उदाहरणम् अस्ति? चित्रग्वग्रम्। अत्र पश्यन्तु चित्रगुशब्दः अस्ति, पुनः अग्रम् अस्ति। अस्तु, चित्रगुशब्दः अस्ति, पुनः अग्रम् अस्ति। अत्र पदान्त गोशब्दः तु अस्ति, पदस्य अन्ते विद्यते गोशब्दः,
किन्तु किम् अयम् एङन्तः वर्तते? नास्ति खलु, उकारान्तः अस्ति। अस्तु, उकारश्च एङ् प्रत्याहारे नागच्छति, नागच्छति खलु। अतः चित्रगुम् इति शब्दः पदान्तः तु अस्ति, पदान्ते अत्र गोशब्दः वर्तते पदस्य अन्ते, यतोहि चित्रभू इति समस्तं पदम् अस्ति, इति समस्तं पदम् अस्ति, अतः गोशब्दः पदान्ते वर्तते, किन्तु अत्र एङन्त गोशब्दः पदान्ते नास्ति। अतः सर्वत्र विभाषा गो इत्यनेन प्रकृतिभावः न भविष्यति। अस्तु, अनेन प्रकृतिभावः न भविष्यति। तर्हि किं भविष्यति? यस्य सामान्येन अत्र विषयः भवति तदेव सन्धिकार्यम् अत्र प्रवर्तिष्यते। अत्र कस्य विषयः? पश्यन्तु, उकारानन्तरम् उ इति इक् प्रत्याहारे आगच्छति, पुनः अ इति अच् प्रत्याहारे आगच्छति, अतः सामान्येन उ, तर्हि उ इत्यस्य स्थाने कः आदेशः भविष्यति? तर्हि चित्र ग्व, पुनः अग्रं मेलयामः, चित्र ग्वग्रम्। अस्तु, एतत् रूपं भवति। यदि अत्र अन्ये सर्वे मेल् कुर्वन्तु कृपया, यदा यदि अत्र एङन्त गोशब्दः न उक्तः अभविष्यत्, तर्हि अत्रापि उकारान्त गोशब्दस्यापि यदि केवलं पदान्त गोशब्दस्य अतिपरे प्रकृतिभावः वदिष्यते, तर्हि अत्रापि पदान्त गोशब्दः अस्ति, अतिपरे वर्तते, अत्रापि प्रकृतिभावकरणेन अनिष्टरूपापत्तिः भवति। अतः एङन्तः इति विशेषणं दत्तं, येन उकारान्त पदान्त गोशब्दस्य अतिपरे प्रकृतिभावः न भवति, अपि तु पूर्वोक्त पूर्वविहित यथा विहित सन्धिकार्यं भवति। अस्तु, अन्यत् अस्ति पदान्त इति विशेषणं, विशेषणद्वयम् अस्ति खलु, तर्हि एङन्त इति विशेषणं दत्तम्, एतदर्थं चित्रग्वग्रम् इत्यत्र प्रकृतिभावः न भवति, अपि तु इको यणचि इत्यनेन यणसन्धिः भवति। पुनः पदान्ते किं? पदान्त इति विशेषणं दत्तम्, इदानीं पश्यन्तु केवलम् एङन्त गोशब्दस्य अतिपरे प्रकृतिभावः इति यदि वदिष्यते, तर्हि गोशब्दानन्तरं ङसि अथवा ङस् कुर्वन्तु, उभयमपि समानम्, ङस् कुर्वन्तु, चिन्ता नास्ति, अत्र अस् इति अवशिष्यते। अस्तु, पुनः गोशब्दात् अस् परे अस्ति, इदानीं ङस् इति विभक्तिः अस्ति खलु, ङसिभ्याम्भ्यस् ङस् ओथाम् षष्ठी एकवचनम्, ये न जानन्ति इदानीं ते अजन्तपुल्लिङ्गप्रकरणे स्पष्टतया ज्ञास्यन्ति, अत्र ङस् प्रत्ययः अस्ति, गोशब्दः अस्ति प्रकृतिरूपं, प्रातिपदिकरूपं केवलं। पुनः इदानीं पदनिष्पत्तिकार्यं चलति, गो इति अत्र पदं नास्ति खलु, पदं नास्ति, अस्तु, यतोहि प्रत्ययकार्यं चलति इदानीं, अतः पदान्त गोशब्दः नास्ति, एङन्तः तु अस्ति अयं, किन्तु पदान्त एङन्तः नास्ति, अतः अत्र प्रकृतिभावः न भविष्यति, यतोहि पदान्त गोशब्दः अपेक्षितः अस्माभिः। इदानीं तु पदकार्यं चलति, इदानीं पदकार्यं चलति, प्रत्यययोजनानन्तरम् एव पदसंज्ञा भवति खलु, पदसंज्ञा केन सूत्रेण भवति? सुप्तिगन्तं पदम्, अतः एतत् सुबन्तम् इदानीं नास्ति। अस्तु, ङस् अपसारयामः, अस् इति त्यजामः, एतत् इदानीं सुबन्तं नास्ति। अस्तु, गोशब्दः इति सुबन्तं नास्ति, सुबन्तं नास्ति, अतः पदमपि नास्ति। अस्तु, एतत् स्पष्टम्, अतः गोशब्दस्य अत्र प्रकृतिभावः न भविष्यति, अपि तु किं कार्यं भविष्यति? तर्हि एकं सूत्रम् अस्ति ङसि ङसोश्च, ङसि ङसोश्च इति सूत्रम् अस्ति,
स्कोश्च एतत् अजन्तपुल्लिङ्गप्रकरणे वयं पठिष्यामः यद्यपि ङस् प्रत्यये परिरेते ङसि प्रत्यये परिरेते च पूर्वरूपस्य अतिरिक्तं विधानम् अस्ति तत् किमर्थम् अस्ति तत् वयं तत्र द्रक्ष्यामः अस्तु हेतुं द्रक्ष्यामः इदानीं सूत्रम् अवगन्तव्यं केवलम् अस्तु तर्हि पदान्त एङन्त गो शब्दः यदुक्तं तत् आवश्यकम् अस्ति तत् उभयम् अपि भवति चेद् एव गोशब्दस्य प्रकृतिभावः भवति अत् परे अस्तु इदानीम् अग्रे चलामः एतस्य मूलं पश्यामः एकवारम् इतोपि सर्वत्र विभाषा गोः इति पुस्तके लिखितम् अस्तु एतस्य अर्थः लिखितः लोके वेदे च ङन्तस्य इत्युक्ते लोके वेदे च एङन्तस्य गोः अति वा प्रकृतिभावः पदान्ते अस्तु एतद् वयं यः कृतवन्तः आसन् खलु पदान्ते गोः अतिपरे विकल्पेन प्रकृतिभावः भवति किन्तु स गोशब्दः एङन्तः अपि भवतु एषा प्रक्रिया लोके वेदे च समाना अस्ति अस्तु पुनः लिखितं गो अग्रम् अत्र पश्यन्तु क्वचित् क्वचित् गो अग्रं तु दत्तं गोग्रम् इति पूर्वरूपघटितं रूपं क्वचित् पुस्तकेषु नोपलभ्यते उदाहरणरूपेण किन्तु एतत् अग्रे दत्तम् अस्ति अवङ्गस्फोटायनस्य इत्यत्रैव दत्तम् अत्र गोग्रम् इति रूपं न दत्तं किन्तु अत्र अवगन्तव्यं वैकल्पिकं रूपं चेत् एकस्मिन् पक्षे किं सूत्रं प्रवर्तते गोग्रम् इत्यत्र पूर्वरूपं यदा भवति तदा किं सूत्रं प्रवर्तते एङापदान्तादति अस्तु यतोहि विकल्पेन एतत् प्रकृतिभावं करोति अतः पुनः अस्ति एङन्त इति विशेषणदानस्य फलं प्रदर्शयति एङन्तस्य किं चित्रगोग्रम् एतत् स्पष्टं खलु एङन्तस्य किम् इत्युक्ते एङन्तस्य गोशब्दस्य इति यदुक्तं तस्य किं प्रयोजनं तर्हि उत्तरम् आयाति चित्रगोग्रम् इत्यत्र प्रकृतिभावाभावः इति अवगन्तव्यम् अस्तु चित्रगोग्रम् इत्यत्र प्रकृतिभावः न भवति इति एङन्तस्य इति विशेषणदानस्य फलम् अस्ति पुनः लिखितं पदान्ते किम् इत्युक्ते पदान्ते इति विशेषणं यद्दत्तं तस्य किं फलं चेत् गोः इति रूपम् अत्र उपस्थापितम् इत्युक्ते यदा गोशब्दात् वयं ङस् प्रत्ययम् आनयामः तर्हि तत् पदं न भवति अतः पदाभावे तत्र प्रकृतिभावः न भवति अपि तु पूर्वरूपं कृत्वा तत्र गोः इति शुद्धं रूपं वयं निष्पादयामः अस्तु पुनः अग्रिमं सूत्रम् अस्माकम् आगच्छति आदेशविधायकम् इत्युक्ते अग्रिमं सूत्रं यदस्ति तत् आदेशं विदधाति अस्तु इत्युक्ते आदेशः कीदृशः भवेत् किं सूत्रम् अस्ति अस्माकम् अनेकाश्चित् सर्वस्य यतोहि अग्रे किम् अस्ति अस्यैव गोशब्दस्य अवङ्ग आदेशविधायकम् एकम् अपरं सूत्रम् आयास्यति अस्तु